सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटिगदारिणे नमः। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः। मद्दत्तं किञ्चित् हिरण्यं स्वीकृत्य मत्कुलस्य समस्त पितॄणां दुरित परिहारः अस्तु इति भवन्तः अनुगृह्णन्तु। सर्वेभ्यो ब्राह्मणेभ्यो नमः। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनश्यन्ति पदे पदे। पापोऽहं पापकर्माहं पापात्मा पापसम्भवः। त्राहि मां प्रपद्यते शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष मां पुरुषोत्तम। ओम यज्ञेन यज्ञमयजन्त देवाः धर्माणि सामान्याः ते हनाकं महिमानः सजन्ते प्रपूरे साध्याः सन्ति देवाः।